श्रीगुरुभ्यो नमः। श्रीमद्विकनसमहागुरवे नमः। ॐ यस्ते मन्यो विदद्वज्रसायकसह वोजः पुष्यति विश्वामानुषको साह्यामदा समार्यन्त्वया आयुजा सहस्कृतेन सहसा सहस्वता मन्युरिन्द्रो मन्युरेवास देवो मन्युर्होता वरुणो जातवेदाः मन्युं विस ईलते मानुषीर्याः पाहिनो मन्यो तपसा सजोषाः अभीहि मन्यो तपसस्तवीयान् तपसा युजा विजहि शत्रून् अमित्रः वृत्रः दस्युः च विश्वावसून्याभारा त्वन्नः त्वं हि मन्यो अभिभूत्योजा स्वयम्भूर्भामो अभिमातिशाहः विश्वजर्षनिस्सहुरिस्सह आवानस्मान् स्वोजः पृतानासु देहि अभागः सन्नवपरे एतो अस्मित वक्रत्वात् विशस्यः प्रचेतः तन्त्वा मन्यो अक्रतुर्जहीलाहं स्वातनूर्बलदेयायमेहि अयन्ते अश्युपमे हर्वान् प्रातेचेनः साहुरे विश्वदायः मन्यो वज्रन्नभिमामावावृत्सहना अदस्यो नतभोऽद्यापेः अभिप्रेहि दक्षिणतो भवामेदा वृत्राणि जङ्गना बभूरि जुहोमि ते तरुणं मध्वो अग्र उभा ऊपां शुप्रधमापि भाव त्वया मन्यो सरधा मारुजन्तो हर्षमाणासो दृशितामरुत्वः तिग्मेशव आयुधा संसिसा आना अभिप्रयं तु नरो अग्निरूपाः अग्निर्वमन्योत्विषतः सहस्वसेनानीर्नः सहुरे हूतयेधि हत्वा यशत्रून् विभजस्व वेदवोजोमिमानो विमृदो अनुदस्व सहस्वमन्यो अभिमातिमस्मे रुजन् मृणन् प्रमृणन् प्रेहि शत्रून् उग्रन्ते पाजो नन्वारुरुद्रे वसीवसं नयस एकजत्वम् एको बहूनामसि मन्यवीडितो विसं युधये संसीसाधि अकृत्वरुत्वया युजा वयं द्युमन्तं घोषं विजयाय कुर्मः विजेशकृतीन्द्रयुवानवब्रवो अस्माकं मन्यो अधिपा भवेह प्रियन्ते नाम सहुरे गृणीमसि विद्मातमत्संयत आबभूत आभूत्या सहजा वज्रसायकसहो बिभर्षि पिभूत उत्तारं कृत्वा नो मन्यो सह मेध्येदि महाधनस्य पुरोहोत संसृजे सन्तुष्टं धनमुभयं समाकृतमस्मभ्यं दत्तां वरुणस्य मन्युः बियं ददाना हृदयेषु शत्रवः पराजितासो अपनिलयन्ताम् धन्वनागा धन्वना जिञ्जयेम धन्वना तीव्रात् समदो जयेम धनुःशत्रून्रपगामं कृणोति धन्वानात् सर्वाः प्रतिशो जयेम शान्ता पृथिवी शिवमन्तरिक्षं द्यौर्नो देव्यभायन्नो अस्तु शिवादिशः प्रदिश उद्दिशो न आपो विश्वतः परिपान्तु सर्वतः शान्तिः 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 मन्युराजाय विद्महे तामसपुत्राय धीमहि तन्नो मन्युः प्रचोदयात्।